त्वं स्वाहा त्वं स्वदा त्वं हि वषट्कार स्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रा मिका स्थिता। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सा त्वं सावित्री त्वं देव जननी परा। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्सन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा समृद्धिरूपान्ते जगदोस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रि महारात्रि मोहरात्रि च दारुणा। त्वं श्री त्वमेश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं शान्ति शान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी भान भुशुण्डी परिगायुधा। सौम्या सौम्यधराशेष सौम्येभ्य स्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचित् वस्तु सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे मया। यया त्वया जगत्स्रष्टा जगत्पादात्यो जगत् सोऽभिनिद्रावसं नीत कस्त्वां स्तोतुमिकेश्वरः। विष्णुशरीरग्रहणम् अहमीशानमेव च कारिदास्ते यदोतस्त्वां कस्तोतुं शक्तिमान् भवेत्। सा त्वमित्थं प्रभावैः उदारैर्देवि संस्तुता मोहयैतौ दुरादर्शौ असुरौ मधुकैडभौ। प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधस्य क्रियतामस्य हन्तुमेधौ महासुरौ।